ओम श्री जगदम्बिकायै नमः। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः अनुष्महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानम् ओं खड्गं चक्रगदेषु चापपरिघान् शूलम्भुशुण्डीं शिरः शङ्खं सन्दधतिं करैस्त्रिनयनां शरवाङ्गभूषावृतां नीलास्मादुतिमास्य पाददशकां सेवे महाकालिकाम् यामास्तौषपिते हरौ कमलजौ हन्तों मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच शावर्णिः सुरतनयो यो मनुः कथयत्यष्टमा निशामय तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः सा बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचसे अन्तरे पूर्वं चैत्रवंशसमुद्भवा सुरतो नाम राजा भूस्तमस्ते क्षितिमण्डले तस्य पाल्यतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवो शत्रवो भूपाः कूलापिध्वंसिनस्तदा तस्य तैर्भवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सातैरुद्धे कूलापिध्वंसभिर्जितः ततः स्वापुरमायातो निजदेशाधिपो भवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहतं तत्रापि स्वपुरे ततो मृगाव्याजेन हतस्वाम्यः स भूपतिः एकाकी है महरुह्य जगाम गहनं वनं सा तत्राश्रममद्दाच्छीर्या द्विजवर्यस्य वेदसः प्रशान्तस्वापदाकीर्णं मुनशिष्योऽपि शोभितं तस्थौ कश्चित् कालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरस्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्रावमत्वा कृष्टचेतनः मत्पूर्वं पालितं पूर्वं मया हीनं पुरं हि तथा मद्भृत्यैस्तैर्सद्भृत्यैर्धर्मतः पाल्यते न वा न जाने सा प्रधानो मे सोरहस्ति सदा मतः मम वैर्यसंवातः कानुभोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुभृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्न महीभिषाभृताम् अशम्यगव्यशीलस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासी वैश्यमेकं ददर्श सः स पृष्टस्तेन कस्त्वं भो हेतुश्च गमनेऽत्र कः शशोक इव कसमात्त्वं दुर्मना इव लक्षसे इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच सा तं वैश्या प्रस्त्रयावनतो नृपम् वैश्य उवाच क्षमाधिरणां वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारै निरस्तश्च धनलोभाद् साधुभिः विहीनश्च धनैर्दारैः पुत्ररादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेगपुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितिः किं नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वित्ता दुर्वृत्ताः किं नु मे सुताः राजोवाच यो निरस्तो भवान् लुब्धैः पुत्रदारादभिर्धनैः तेषु किं भवता स्नेहमद्वत्नाति मानसं वैश्यो उवाच एवमेतद्यथार्थ प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यज्य प्रतिस्नेहं धनलुब्धैः निराकृतः पतिस्वाजनाहार्दं च हार्दिस्ते स्वैव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुडेष्वपि बन्धुषु तेषां कृते निःश्वासो दौर्मनस्यां च जायते करोमि किं यन्न मनस्ते स्वप्रीतिसु निष्ठुरं मार्कण्डेय उवाच
ततस्तौ सहितो विप्र तं मुनिं समुपस्थितौ समाधिर्णां वैश्यौषौ च पार्थिवसत्तमः कृत्वा तु तौ यथा न्यायं यथाहं तेन संविदम् उद्विष्टौ कथाः कश्चित् चक्रतुर्वैश्य पार्थिवौ राजोवाच भवानस्त्वामहं पृष्टो मक्षमयकं वदस्व तद दुःखाय न मे मनसा स्वाचित्ताय ततां विना ममत्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं चान्ये कृतः पुत्रैर्दारैर्भित्तैस्ततोज्झितः स्वजनेन च शक्त्यस्ते श्रोताहार्दितथाप्यति एवमेष तथाहं ताद्वावप्यन्तदुःखितौ दिष्टदोषैः विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभागा यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिर्वाच ज्ञानमस्ते समस्तस्य जन्तोर्विषयगोचरे विषयस्य महाभागा याति चैवं पृथक् पृथक् दिवाङ्गनाः प्राणिनः केचित् दात्रा मन्दास्तथा परे केचित् दिवा तथा रात्रौ प्राणिनस्तुल्लदिष्टया ज्ञानिनो मनुजाः सत्यं किं तु ते नहि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षे मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां चेत्तेषां तुल्यमन्न ततो भयोः ज्ञाने विशतपश्यैतान् पतङ्गाक्षावचङ्क्षुषो कर्णमोक्षादितान् मोहात् पीड्यमानानपिक्षुधा मानुषा मनुजव्याघ्रासा विलासाः श्रुतान् प्रति लोभात् प्रत्युपकाराय नन्मेतान् किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पते महामाया हरेश्चैषा तया सम्मोह्यते जगात् ज्ञानिनामपि चेतांसे देवी भगवती हि सा बलादाकृष्य मोहाया महामाया प्रयक्षते तया विसृज्यते विश्वं जगदे तच्चराचरं शैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् बभ्रेति कथामुत्पन्ना सा कर्म्याश्च किं दुजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं सोतमिक्षामि तत्त्वोऽहं विदां वर ऋषिर्वाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्ने तदा लोके सा नित्याप्यधीयते योगनिद्रां यदा विष्णु जगत्ये कारणविक्रीडे आस्तीर्यसे स्म भजत्कल्पान्ते भगवान् प्रभुः तदा द्वावसुरो घोरो विख्यातौ मधुकैटभो विष्णु कर्णमलोदभूतौ हन्तुं ब्रह्माणमुद्यतौ शानाभिकमले विष्णो स्थितो ब्रह्मा प्रजापति दृष्ट्वास्तावसुरौ चोग्रौ प्रसुप्तुं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनारथाय हरेर्हरिनेत्कितालयां विश्वेश्वरीं जगद्धात्रीं स्थितसंहारकारिणीं निद्रां भगवतीं विष्णोरुता रतुलां तैजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारा स्वरात्मिका क्षुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषता त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयि तद्धार्यते विश्वं त्वयि तत्सृज्यते जगत् त्वयि तत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विशिष्टौ शिष्टरूपा त्वं स्थितरूपा च पालने तथा संहृतरूपान्ते जगतोऽस्य जगन्महे महाविद्या महामाया महामेधा महास्मृति महामोहा च भवती महादेवी महासुरे प्रगत्यस्त्वं च सर्वस्य गुणत्रय विभावनी कालरात्रिर्महारात्रिर्मोरात्रिश्च दारुणा त्वं श्रीस्त्वं ईश्वरीस्त्वं हरिस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिश्चान्तरेव च खड्गनी शूलनी घोरा गदनी चक्रणी तथा शङ्खनी चापनी बाणा भुषुण्डी परिघायुधा सौम्या सौम्यतरा शेषा सौम्य बृहस्पति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु शस्तवा किलात्मके तस्य सर्वस्य शक्तिः सा त्वं किमस्तु यसे तदा यया त्वया जगत्सृष्टा जगत्पात्यत्यो जगात् शोपनिद्रावसन्नीतः कस्त्वामस्तोतुमहेश्वरः विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोस्तास्त्वं कः स्तोतुं शक्तिमान् भवेत् शातुमित्थं प्रभावैः स्वैर्दारैर्देवि संस्तुता मोह्यैतो दुराधर्षा वसुरो मधुकैटभो प्रबोधं च जगत्स्वामी
नियतामुच्यतो लघो बोधास्य कृतामस्य हन्तुमेतो महासुरो ऋषिर्वाच एवमस्तु ता तदा देवी तामसी तत्प्रवेद सा विष्णोः प्रबोधनार्थाय नियन्तुं मधुकैटभौ नेतस्य नासिका बाहु हृदयेभिस्ततसोरसः निर्गम्य दर्शने तस्थौ ब्राह्मणो व्यक्तजन्मनः उस्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनास्ततः शाददिशे च तौ मधुकैटभौ दुरात्मानवतवीर्या पराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्राह्मणं जनितोद्यमौ तमुस्ताय ततस्ताभ्यां योधे भगवान् हरि पर्चमस सहस्राणि बाहौ प्रहरणो विभूतावप्यतिबलो नमत्तौ महामाया विमोहितौ उक्तवन्तौ वरोसमत्तौ व्रियतामिति केशवं श्रीभगवानुवाच भवेतामद्दमे तुष्टौ मम मध्याबुभावपि किमन्येन वरेणात्र एतद्विद्यमतं मम वाञ्छिता ऋषिर्वाच वाञ्छिताभ्यामिति तदा सर्वमापोमयं जगत् विलोकिताभ्यां गतितो भगवान् कमलेक्षणा आवां जाहिनि यत्रोर्वि शरलेन परिप्लुता ऋषिर्वाच एव तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छन्ये जगनेः शिरसीतयोः एवमेषा समुत्पन्ना ब्राह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ जय जय श्री मार्कण्डे पुराणे सावर्णिके मनवन्तरे देवी महात्मे मधुकैटभ नाम प्रथमो विरामः शत्याः सन्तो मुदीय संकल्पितकामाः हरिर्पणमस्तु जगदम्बार्पणमस्तु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते।